आंजनेयाय नमः सर्वोपचार भोजामर्पयामि ओम भद्रकर्णे विधातो तच्चम्योरार धीमहि गातु विघ्नाय गातु विघ्नते दैवे तेभ्यः गातु वेजो सन्नो सुदे शांति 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 है सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स्वभूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशामलं पुरुष एवेदं सर्वं यद्भूतं यच्छ भूमिम् उदामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमा अधोऽध्यायागुष्वपुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्य अमृतं दिवि त्रिपादोर्गोदयत्पुरुषः पादोऽस्येहाभवात्मनः ततं विश्वं व्यक्रामत शासनानसने अभि तस्माद् विराड जायत विराजो अधिपौरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमतोत्पुरः यत्पुरुषेण विषा दैवायिग्नमतन्वत वसन्तो अस्यासीता अज्यं ग्रीष्म त्रिसप्तसमितकृताः देवायिर्जिघ्नन्तन्मानाः अपन्नं पुरुषं पशुं तय्यज्ञं बहिर्षे प्रोक्षण्ण पुरुषं जातमकृतः तणिरेण वा यजन्त साध्यार्षयच्चये तस्मात् यज्ञः सर्वभूतः ऋतस्सामानि यज्ञरे चन्धागुंसि यज्ञरे तस्मात् यजुस्तस्मात् जायत आंजनेयाय नमः सर्वोपचार भोजामर्पयामि ओम भद्रकर्णे विधातो तच्चम्योरार धीमहि गातु विघ्नाय गातु विघ्नते दैवे तेभ्यः गातु वेजो सन्नो सुदे शांति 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 है सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स्वभूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशामलं पुरुष एवेदं सर्वं यद्भूतं यच्छ भूमिम् उदामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमा अधोऽध्यायागुष्वपुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्य अमृतं दिवि त्रिपादोर्गोदयत्पुरुषः पादोऽस्येहाभवात्मनः ततं विश्वं व्यक्रामत शासनानसने अभि तस्माद् विराड जायत विराजो अधिपौरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमतोत्पुरः यत्पुरुषेण विषा दैवायिग्नमतन्वत वसन्तो अस्यासीता अज्यं ग्रीष्म रघुनाथर नादाय सीताय पदे नमः दासरदाय विद्महे सीतवल्लभाय धीमहि तन्नो रामचंद्र प्रचोदयात् रामानुजा विद्महे वेदवती धीमहि तन्नो सीतादेवी प्रचोदयात् ओम हरि मर्कट मर्कटाय नमः आंजनेयाय नमः सर्वोपचार भोजामर्पयामि ओम भद्रकर्णे विधातो तच्चम्योरार धीमहि गातु विघ्नाय गातु विघ्नते दैवे तेभ्यः गातु वेजो सन्नो सुदे शांति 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 है सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स्वभूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशामलं पुरुष एवेदं सर्वं यद्भूतं यच्छ भूमिम् उदामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमा अधोऽध्यायागुष्वपुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्य अमृतं दिवि त्रिपादोर्गोदयत्पुरुषः पादोऽस्येहाभवात्मनः ततं विश्वं व्यक्रामत शासनानसने अभि तस्माद् विराड जायत विराजो अधिपौरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमतोत्पुरः यत्पुरुषेण विषा दैवायिग्नमतन्वत वसन्तो अस्यासीता अज्यं ग्रीष्म रघुनाथर नादाय सीताय पदे नमः दासरदाय विद्महे सीतवल्लभाय धीमहि तन्नो रामचंद्र प्रचोदयात् रामानुजा विद्महे वेदवती धीमहि तन्नो सीतादेवी प्रचोदयात् ओम हरि मर्कटाय सीताय पदे नमः दासरदाय विद्महे सीतवल्लभाय धीमहि तन्नो रामचंद्र प्रचोदयात् रामानुजा विद्महे वेदवती धीमहि तन्नो सीतादेवी प्रचोदयात् ओम हरि मर्कट मर्कटाय नमः।